कुशमेन्द्रकराब्जोत्तम राघवेन्द्र गुरुप्रियं श्री सुरेन्द्र गुरोर्पादपद्मे रागस्य मीडना अस्मद्गुरुचरणानां चरणाभरणा पुरः प्रणिमं चरणं कलये येभ्यो माता मधुमत्पिन्वा देवयपीयो सन्ध्यो हृदे निरत्रे परः एवामित्रे विश्वदेवाय कृष्णे नित्ये रविधे मनमदाः विद्भिः सहना भवतु सह वीर्यं करवावहै ॐ शान्ति शान्ति शान्तिः संयोरावृणीमहे गातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः शन्नो अस्तु द्विपदे ॐ शान्ति शान्ति शान्तिः सहस्राक्षसहस्रपात् अत्यधिष्ठतजाङ्गुलम् यद्भूतं यच्च भव्यम् दण्डेनाधिरोहति आज्ञायागश्च पूरुषः कृपादस्यामृतं दिवि पादोऽस्येना भवात् पुनः शासनानशने अभि विलानो अधिपूरुषः पश्चाद्भूमिमतो पुनः देवायज्ञमतन्वता ग्रीष्मयुग्मशरद्रविः सप्तसमिधकृताः अभद्नं पुरुषं पशुं पुरुषं जातमक्षरतः साध्या ऋषयश्च संवृतं वृषदाज्यम् आरण्यान् ग्राम्याश्च ये उचस्सामानि जग्निरे यजुस्तस्मादजायता ये केचोभयादतः तस्माज्जाता अजापयः तदिथा व्यगल्मयन् बाहुरोपादामुच्येते बाहुराजन्यकृतः पद्भ्यां शूद्रो अजायत चक्षुः सूर्यो अजायत प्राणाद्वायुरजायत शीर्ष्णोऽद्यो समवर्तत तथा लोकागमकल्पयन् आदित्यवर्णं तमसस्तु पारे नामानि कृत्वा विवदन् यदास्ते शक्रप्रविद्वान् प्रदिदश्च तस्रः नान्यपन्था अयनाय विद्यते तानि धर्माणि प्रथमान्यासन् यत्र पूर्वे साध्यात् सन्ति देवाः
विश्वकर्मणः समवर्ततानि तत्पुरुषस्य विश्वमाजानमग्रे आदित्यवर्णं तमसः परस्तात् नान्यः पन्था विद्यते जनाय अजायमानो बहुधा विजायते मरीचीनां पदमिच्छन्ति वेदसः यो देवानां पुरोहितः नमो ऋचाय ब्राह्मये देवा अग्रे तदब्रुवन् अस्य देवा असन्वजे अहोरात्रे पार्श्वे अश्विनौ व्याक्तम् उन्मनिजान तच्छय्यो नावृणीमहे गातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः शन्नो अस्तु द्विपदे ॐ शान्ति शान्ति शान्तिः ॐ केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः ॐ विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः मधुक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः मत्स्याय नमः कूर्माय नमः वराहाय नमः नारसिंहाय नमः वामनाय नमः भार्गवाय नमः रामाय नमः कृष्णाय नमः बुद्धाय नमः कल्किने नमः ॐ विश्वाय नमः ॐ विष्णवे नमः वषट्काराय नमः ॐ भूतभूतभुवे नमः ॐ भूतकृते नमः ॐ भूतवृते नमः ॐ भावाय नमः ॐ भूतात्मने नमः ॐ भूतभावनाय नमः ॐ भूतात्मने नमः ॐ परमात्मने नमः ॐ भूतानां परमात्मने नमः अव्ययाय नमः ॐ पुरुषाय नमः ॐ साक्षिणे नमः ॐ क्षेत्रज्ञाय नमः अक्षराय नमः ॐ योगाय नमः ॐ योगविनायत्रे नमः प्रधानपुरुषेश्वराय नमः ॐ नारसिंहोभे नमः श्रीमते नमः ॐ केशवाय नमः ॐ पुरुषोत्तमाय नमः परस्मै नमः ॐ सर्वाय नमः ॐ शर्वाय नमः ॐ शिवाय नमः ॐ स्थाणवे नमः ॐ भूताने नमः अव्यायतये नमः ॐ संभवाय नमः ॐ वामनाय नमः ॐ भर्त्रे नमः अवक्त्रे नमः ॐ प्रभवाय नमः ॐ प्रभवे नमः ईश्वराय नमः ॐ स्वयं मुखमङ्गजम् गोविन्दस्य रदानित्यं नित्यानन्दमदप्रदम् पूर्णानन्दस्य रामस्य अनुरागावलोकनम् गोवर्गं पारमेष्ट्यादि पददाय मुक्तिदम् नैवो नामृगणाङ्गं निर्गुणानां जातयः सुजनोदरि समृद्धि पूर्णचन्द्रो गुणार्णवः परमाजगोरे नवे दुष्टजनपोदवह्नये चिदजित्पेदमविदं विदायादाय मुञ्जते मन्तगुणसारोऽपि मन्दहारेण विक्षितः
सान्द्रबोधायुधाश्रेषु विस्मृतमनदेहरो राघवेन्द्रार्पितधिये योगीन्द्रार्पितसूनवे पूर्णप्रज्ञपदां बोधिपूर्णेन्दुमकलङ्किनम् कृपारसामृतां बोधिमपारमहिमान्वितम् मन्दारजनसन्दोहमन्दारदर्शन्निभम् वसुधाकरविख्यातं वैराग्यादिगुणाणवम् वादेन्द्रियतीराय वरदाय वरान्तिनाम् धरणीमण्डले ख्यातं धैर्यात्